श्री श्रीगणनायकाष्टकम् एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णार्जनधरं नागयज्ञोपवीतिनं बालेन्दुसकलामौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दम् मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मत्तं वन्देहं गणनायकं चित्ररत्नविचित्राङ्गं चित्रमालाभिभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं मूषकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकं यक्षकिन्नरगन्धर्व सिद्धविद्याधरैः सदा स्तूयमानां महाबाहुं वन्देऽहं गणनायकम् सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रधातारं वन्देऽहं गणनायकं गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत् इति श्रीगणनायकाष्टकं सम्पूर्णम्